रुद्रो बाहुतिरा बभ्रु विश्वयोनि सुतिस्रवः अमृतं शाश्वतात्मानो वरारोहो महात्मपः सर्वांगा सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यांगो वेदांगो वेदवित्कविः लोकाध्याक्ष सुराध्याक्षो धर्माध्याक्ष कृताकृतः चतुरात्मा चतुर्व्योहः चतुर्दष्ट चतुर्भुजः राजिष्णुर्भोजनभोक्ता सहिष्णो जगदाधीशः अनङ्गो विजयेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघस्तुतिरुचितः अतीन्द्रचन्द्रः सम्भूतपानीयमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महस्वो महाबलः महाभूते महादेवो महासत्ये महागतिः हरिदेवस्य महात्रितु महेशासो महेभक्ता श्रीनिवासा सकागतिः अनुरुद्धो सुरानन्दो गोविन्दो गोविदापतिः हरिचिन्नामनो हंसः सुवर्णभुजङ्गोत्तमः हिरण्यनाभः प्रतापः पद्मनाभः प्रजापतिः अमृत्युधर्मदुःखः सन्धातः सन्धिनास्तिरः आधोरुग्नशलाशास्ता विश्वदात्मा सुरारिः गुरुर्गुरुक्रमो धाम सत्यपराक्रमः निलिसहस्राग्रे वाचास्पतिर्वादिः अग्रनिद्रामणि श्रीमान् न्यायो नेत्रसंविग्रहः सहस्रमूर्धा विश्वात्मा सहस्राक्षे सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्ता सम्प्रवर्तनः अहं संवृत्तयो वग्ने अनिरोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वबुद्धिविभुः